सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन् मार्गे मुनीश्वरान् वृतान्तः श्रूयते सर्वै किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुः दुर्गेयमिति चापरे मोके भूतास्तथान्येतो कियन्तस्तु पलायिताः हाहाकारो महानासेत् त्रैलोक्ये विस्मयावहः वेद वेदान्त घोषैश्च गीता पाठैर्विबोधितम् भक्ति ज्ञान विरागाणाम् नोदत्तिष्ठत्रिकम् यदा उपायो नापरोस्तेते कर्णे कर्णे जपञ्जनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत् कथं शक्यते वक्तुम् इतरैरिह मानुषैः एवं ऋषिगणे पृष्टे निर्णयोक्तम् दुरासदम् ततश्चिन्तातुरस्तोथा बदरे वनमागतः तपश्चरामि चात्रेते तदर्थम् कृतनिश्चयः तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो भवत् कुमाराब्रुवतां शीघ्रम् कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायन संयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तन तत्पराः लीलामृतरसोन्मत्ताः कथा मात्रैकजीविनः हरिः शरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मान्न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरे पुरा भूमौ निपतितौ सद्यौ यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि देने दयापरैः अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरम् भक्तिज्ञानविरागाणाम् सुखमुत्पद्यते कथम् स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारा ऊचुः मां चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपाय सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणी योगभास्करः त्वयि चित्रं न मन्तव्यम् भक्त्यर्थमनुवर्तिनि घटते कृष्णदासस्य भक्तेः संस्थापना सदा ऋषिभिर्बहवो लोके पन्था न प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थाः सतु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टम् व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाद्य स्थिरचित्तप्रसन्नधीः द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचकाः सत्कर्मसूचको नूनम् ज्ञानयज्ञस्मृतो बुधैः श्रीमद्भागवतालापः स तु गीतं शुकादिभिः भक्तिज्ञानविरागाणाम् तद्घोषेण बलं महत् व्रजिष्यति द्वयो कष्टम् सुखम् भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ते श्रीमद्भागवतध्वनेः कलिर्दोषा इमे सर्वे सिंहशब्दात् वृका इव ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यते
नारद उवाच वेद वेदान्तघोषैश्च गीतापाठै प्रबोधितम् भक्तिज्ञानविरागाणाम् नोदत्तिष्ठत्रिकम् यदा श्रीमद्भागवतालापात् कथम् बोधमिष्यते तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु संशयम् येनम् भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्य शरणागतवत्सलाः कुमारा ऊचुः वेदोपनिषदाम् सारात् जाता भागवते कथा अत्युत्तमा ततो भाते पृथग्भूता फलाकृते आमूलाग्रम् रसः तिष्ठन् आस्ते न स्वाद्यते यथा स भूय सम्पृथग्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितम् सर्पिः न स्वादायोपकल्पते पृथग्भूतम् हि तद्गव्यम् देवानाम् रसवर्धनम् इक्षुणामपि मध्यान्तम् शर्करा व्याप्य तिष्ठते पृथग्भूता च सा मिष्टा तथा भागवते कथा इदम् भागवतम् नाम पुराणम् ब्रह्म संहितम् भक्तिज्ञानविरागाणाम् स्थापनाय प्रकाशितम् वेदान्तवेदसुस्नाते गीताया अपि कर्तरे परितापवते व्यासे मुह्यत्य ज्ञानसागरे तदा त्वया पुरा प्रोक्तम् चतुश्लोकसमन्वितम् तदेयश्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतम् श्राव्यम् शोकदुःखविनाशनम् नारद उवाच यद्दर्शनम् च विनिहन्त्य शुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्दितानाम् निःशेषशेषमुखगीतकथैकपानाः प्रेम प्रकाशकृतये शरणम् गतोऽस्मि भाग्योदयेन बहुजन्म समार्जितेन सत्सङ्गमम् च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशम् विधाय हि तदोदयते विवेकः इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः भक्ति के कष्ट की निवृत्ति। नारद उवाच ज्ञानयज्ञम् करिष्यामि शुकशास्त्र कथोज्ज्वलम् भक्तिज्ञानविरागाणाम् स्थापनार्थम् प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलम् तद्वाच्यतामिह महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः क्रियद्भिर्दिविषैः श्राव्या श्रीमद्भागवते कथा को विधिस्तत्र कर्तव्यो ममेदम् ब्रुवतामितः कुमारा ऊचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने गङ्गाद्वारसमीपे तु तटमानन्दनामकम् नाना ऋषिगणैर्जुष्टम् देवसिद्धनिषेवितम् नानातरुलताकीर्णम् नवकोमलवालुकम् रम्यमेकान्तदेशस्थम् हेमपद्मसुसौरभम् यत्समीपस्थजीवानाम् वैरम् चेतसि न स्थितम् ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्थम् निर्बलम् चैव जराजीर्णकलेबरम् तद्वयम् च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्र भागवते वार्ता तत्र भक्त्यादिकम् व्रजेत कथा शब्दम् समाकर्ण्य तत्रिकम् तरुणायते